Hello, my name is Samhita. Mudakarata modakam saravimuti sadhakam kaladharavatam sakam vilasi loka rakshakam. Mudakarata modakam saravimuti sadhakam kaladharavatam sakam vilasi loka rakshakam. Anayakaikanayakam विनाशिते बदैत्यकं नता शुभाशुनाशकं नमामि तं विनायकम् नते तराति भीकरं नवोदिताकभास्वरं नमत्सुरारिणि जडं नतात्तिकापदोद्गरं तुरेश्वरं मिरीश्वरं गणेश्वरं गणेश्वरं महेश्वरं तमस्ते परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दलेतरोदरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनु भाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारिणम्. Thank you, Samhita. So you know that the time duration time, that is 90 seconds. Chala chakkuga paadindi Samhita. Very good, Kanna. Very good.